अथ प्राधानिकरहस्यम् ॐ अस्य श्रीसप्तशतीरहस्यत्रयस्य नारायण ऋषिः अनुष्टुप्छन्दः श्रीमहाकाली महालक्ष्मी महासरस्वत्यो देवताः यथोक्तफलावाप्त्यर्थम् जपे विनियोगः। राजोवाच भगवन्नवतारा मे चण्डिकायास्त्वयोदिताः एतेषाम् प्रकृतिम् ब्रह्मन् प्रधानम् वक्तुमर्हसि आराध्ययन्मया देव्या स्वरूपं येन वै द्विजा विधिना ब्रूहि सकलं यथावत् प्रणतस्य मे। ऋषिरुवाच इदं रहस्यं परममनाक्षेयं प्रचक्ष्यते भक्तोऽसीति न मे किञ्चित्तवाच्यं नराधिपा सर्वस्याद्या महालक्ष्मी स्त्रीगुणा परमेश्वरी लक्ष्यालक्ष्यस्वरूपा सा व्याप्य कृत्स्नम् व्यवस्थिता मातुरुङ्गम् गदाम् चेटम् पानमात्रम् च बिभ्रति नागम् लिङ्गम् च योनिम् च बिभ्रति नृपमूर्धनि तप्तकाञ्चन वर्णाभा तप्तकाञ्चन भूषणा शून्यम् तदखिलम् स्वेन पूरयामास तेजसा शून्यम् तदखिलम् लोकम् विलोक्य परमेश्वरी बभार परमम् रूपम् तमसा केवलेन हि सा भिन्नाञ्जनसङ्काशादंष्टाञ्चितवरानना विशाललोचना नारी बभूव तनुमध्यमा खड्गपात्रशिरश्चेतैरलङ्कृतचतुर्भुजा कबन्धहारम् शिरसा बिभ्राणाहि शिरस्रजम् सा प्रोवाच महालक्ष्मीम् तामसीम् प्रमदोत्तमा नाम कर्म च मे मातर्देहि तुभ्यम् नमो नमः ताम् प्रोवाच महालक्ष्मीस्तामसीम् प्रमदोत्तमा ददामि तव नामानि यानि कर्माणि तानि ते महामाया महाकाली महामारी क्षुधादृशा निद्रा दृष्टा चैकवीरा कालरात्रिर्दुरत्यया इमानि तव नामानि प्रतिपाद्यानि कर्मभिः येभिः कर्माणि ते ज्ञात्वा योधीते सोऽश्नुते सुखम् तामित्युक्त्वा महालक्ष्मी स्वरूपमपरम् नृपा सत्त्वाख्येनातिशुद्धेन गुणेनेन्दुप्रबन्धौ अक्षमालाङ्कुशधरा वीणा पुस्तकधारिणी सा बभूव वरा नारीणामान्यस्ती च सा ददौ महाविद्या महावाणी भारती वाक्सरस्वती आर्या ब्राह्मी कामधेनुर्वेदगर्भा च धीश्वरी अथोवाच महालक्ष्मीर्महाकालीम् सरस्वतीम् युवाञ्जनयताम् देव्यौ मिथुने स्वानुरूपतः इत्युक्त्वा ते महालक्ष्मीः ससर्ज मिथुनम् स्वयम् हिरण्यगर्भौ रुचिरौ स्त्रीपुंसौ कमलासनौ ब्रह्मन्विधे विरञ्चेति धातरित्याहतम् नरम् श्रीः पद्मे कमले लक्ष्मीत्याह माता च ताम् स्त्रियम् महाकाली भारती च मिथुने सृजतः सह एतयोरपि रूपाणि नामानि च वदामि ते नीलकण्ठम् रक्तबाहुम् श्वेताङ्गम् चन्द्रशेखरम् जनयामास पुरुषम् महाकाली सिताम् स्त्रियम् सरुद्रः शङ्करस्थाणुः कपर्दी च त्रिलोचनः त्रयीविद्या कामधेनुः सा स्त्रीभाषाक्षरास्वरा सरस्वती स्त्रियम् गौरीम् कृष्णम् च पुरुषम् नृपा
जनयामास नामानि तयोरपि वदामि ते विष्णुः कृष्णो हृषीकेशो वासुदेवो जनार्दनः उमा गौरी सती चण्डी सुन्दरी सुभगा शिवा एवं युवतयः सद्यः पुरुषत्वं प्रपेदिरे चक्षुष्मन्तोऽनुपश्यन्ति नेतरे तद्विदो जनाः ब्रह्मणे प्रददौ पत्नीं महालक्ष्मीर्नृपत्रयीं रुद्राय गौरीं वरदां वासुदेवाय च श्रियम् स्वरया सह सम्भूय विरिञ्चोण्डमजीजनते बिभेद भगवान् रुद्रस्तद्गौर्या सह वीर्यवान् अण्डमध्ये प्रधानाधिकार्यजातमभून्नृप महाभूतात्मकं सर्वं जगत्स्थावरजङ्गमम् पुपोष पालयामास तल्लक्ष्म्या सह केशवः सञ्जहार जगत्सर्वं सह गौर्या महेश्वरः महालक्ष्मीर्महाराज सर्वसत्त्वमयीश्वरी निराकारा च साकारा सैव नानाभिधानभृते नामान्तरैर्निरूप्यैषा नाम्नान्येन केनचित् इति प्राधानिकं रहस्यम् जगदम्बार्पणमस्तु।